कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षेयमामृतात् जातवेदसे सुनवामसोममराति यदोनितः निवेदः सनः परशरदि दुर्गानि विश्वानावेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्ते वैरोजनीं कर्मफलेषु जुष्टा दुर्गां देवीं शरणमहं प्रपद्ये हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणः अश्वपूर्वां रतमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवीषु सदा कांसो अस्मितां हिरण्यप्राकारमार्द्रां ज्वलन्तीं दृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रिय चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तराजाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रे कीर्तिवृद्धिं ददातु मे ओम ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्च अग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुव अयं मुहूर्तः सुमुहूर्तः अस्तो सुप्रतिष्ठितमस्तु सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता बलसिद्धिरस्तु ओम इदं विश्वचक्रमे त्रेता निदेपद समूढपश्यपाकं सुरे विष्णुर विष्णुर विष्णुः mana sana apa jadi gitu